अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। तत्र इदानीं 17,100 तमा कारिका ज्ञानं कथं शब्दभावरूपेण उत्पद्यते इति विषये मतत्रयं तत्र मतद्वयं तत्र उक्तम्। अजस्रवृत्तिर्यः शब्द सूक्ष्मत्वान्नोपलभ्यते वचनाद् वायुरिव स स्वनिमित्तात् प्रतीयते इति द्वितीयं मतं। ततः पूर्वं तु कारिकाद्वयं तत्र समनोभावमापद्य तेजसा पागमागतः इत्यादि तत्र तद्विषये चर्चा जाता अस्ति। तर्हि तत्र तृतीयं मतं तत्र कस्मिन् विषये ज्ञानस्य शब्दभावापत्तिविषये तृतीयं मतमस्ति। तत्र अग्रिमा कारिका तत्र तत्र वयं पश्यामः सिद्धान्तिमतमाह इति उक्तम्। सिद्धान्तिनः तत्र मतं तत्र उच्यते। प्राण तत्र एवमस्ति, तत्र किञ्चित् तस्य विषये वदामि। तत्र एवं शब्दानां भावद्वयम्, एकं तु प्राणाधिष्ठितम् अपरं तु बुद्ध्यधिष्ठितम् इति। तस्य शब्दस्य एकं प्राणाधिष्ठानम् इति अस्ति, बुद्ध्यधिष्ठानम् इति। प्राणरूपमपि अस्ति, बुद्धिरूपमपि अस्ति इति। प्राणे भिन्नशक्तिद्वयमस्ति, एकं तु प्राणशक्ति प्राणरूपता, अपरं तु बुद्धिरूपता इति। तस्मिन् विषये इदानीं ततः एतस्य आरम्भः। तस्मिन् विषये तत्र वयं कारिकां पठामः, कारिकां पठित्वा अग्रे गच्छामः। तस्य प्राणे च या शक्तिर् या च बुद्धौ व्यवस्थिता विवर्तमाना स्थानेषु तैषा भेदं प्रपद्यते। पुनरेकवारं। तस्य प्राणे च या शक्तिः या च बुद्धौ व्यवस्थिता विवर्तमाना स्थानेषु तैषा भेदं प्रपद्यते। एवमस्ति, तस्य प्राणे च या शक्तिः या च बुद्धौ व्यवस्थिता विवर्तमाना स्थानेषु सैषा भेदं प्रपद्यते इति अस्ति। तस्य प्राणे च या शक्तिः बुद्धौ च व्यवस्थिता विवर्तमाना स्थानेषु सैषा भेदं प्रपद्यते इति पदच्छेदः। तत्र तस्य इति अस्ति। तस्य इत्युक्ते
शब्दस्य इत्यर्थः। तस्य इति शब्दस्य प्राणे बुद्धौ च या शक्ति, प्राणे बुद्धौ च अर्थात वृत्ति विशिष्ट अंतःकरणे इत्यर्थः। इत्युक्ते शब्दस्य प्राणरूपं प्राणरूपा बुद्धिरूपा च या शक्ति भवति, या स्पष्टीकरण शक्ति भवति। शब्दस्य प्राणरूपा बुद्धिरूपा तत्र द्वयमपि अस्ति। आत्मा बुद्ध्या समत्यर्थान् इति अस्ति। तत्र प्राणवायुम् आविशति इति तत्र प्राणं आविशति इति तत्र पूर्वमेव अस्माभिः उक्तमस्ति। कारणं तत्र प्राणरूपमपि अस्ति बुद्धिरूपमपि अस्ति। तर्हि प्राणरूपा बुद्धिरूपा च या शक्तिः अस्ति सा व्यवस्थिता अस्ति, सा तु अस्ति एव। अर्थात् शब्दस्य अधिष्ठानद्वयं, शब्दस्य अधिष्ठानद्वयं प्राणाधिष्ठानं बुद्ध्यधिष्ठानम् इति। तत्रैव वस्तुतः शब्दस्य अधिष्ठानं भवति, तत्रैव शब्दः भवति। प्राणमपि प्राणाः अपि अनन्तरं बुद्धिरपि। अर्थात् अत्र उभयाधिष्ठानयोः अर्थात् द्वयोः अधिष्ठानयोः या शक्तिः स्थिता अस्ति सा एव शक्तिः कंठः तालु इत्यादीनां संयोग विभागेन शब्दरूपेण विवर्तितो भूत्वा वर्णध्वनिरूपेण बहिरायाति इत्यर्थः। बहिरायाति कथं? शब्दस्य अधिष्ठानद्वयम् आधारः किं किमस्ति? एक प्राणाधिष्ठितं प्राणाधिष्ठानम् अपरं तु बुद्ध्यनुष्ठानम्। उभयत्र अधिष्ठानद्वयोः वर्तमान शक्तिः कंठताल्वादिस्थानेषु संयोग विभागाभ्यां शब्दरूपेण विवर्तितो भूत्वा शब्दरूपेण परिणतो भूत्वा किं भवति? वर्ण ध्वनिरूपेण बहिरायाति इत्यर्थः। तस्मात् प्राणरूपा शक्ति बुद्धिरूपा शक्ति या अस्ति सा तु व्यवस्थिता अस्ति, तदस्ति इत्येव, तद् व्यवस्थिता अस्ति। व्यवस्थिता इति अस्ति अत्र अस्ति इति अस्माभिः योजनीयम्। तर्हि तस्य प्राणे बुद्धौ च या शक्तिः व्यवस्थिता अस्ति, निश्चितरूपेण तत्र अस्ति इति कथयन्ति अथवा अङ्गीकृतमस्ति, सा शक्तिः सा एषा शक्तिः। शब्दस्य या शक्ति पूर्वमुक्ता बुद्धिरूपेण प्राणरूपेण च या शक्ति अस्ति व्यवस्थिता अस्ति सा शक्तिः। अर्थात् तत्र अस्माभिः एतद् वक्तव्यं भवति उभये अपि शक्तिः, अर्थात् शक्तिद्वयमपि इति अस्माभिः योजनीयं। सा एषा शक्तिः अर्थात् प्राणरूप बुद्धिरूप च या शक्ति किं भवति? स्थानेषु इत्युक्ते वायोः संयोग विभागाभ्यां स्थानेषु विवर्तमान भेदं प्रपद्यते। स्थानेषु इत्यनन्तरं वायोः संयोग विभागाभ्याम् इति अस्माभिः तत्र अध्यार्तव्यम्। वायोः संयोग विभागाभ्याम् इति तत्र अध्याहर्तव्यम्। स्थानेषु वायोः संयोग विभागाभ्यां तत् तत्र नास्ति, तदस्माभिः स्वीकर्तव्यम्। वायोः संयोग विभागाभ्यां शब्दत्वेन विवर्तमाना, शब्दत्वेन इति तत्र नास्ति, तदपि अस्माभिः अध्याहर्तव्यम्। शब्दत्वेन विवर्तमाना
भेतं प्रपद्यते। भेतं प्रपद्यते। भेतं नाम शब्दत्वेन विवर्तितो भवति। अहं पूर्वम् उक्तवान्, शब्दरूपेण विवर्तितो भूत्वा का च ट त प इत्यादि कचटतपादि भेतं प्रपद्यन्ते। भेतं प्रपद्यते। कचटतपादि भेतं प्रपद्यते। भेतं प्रपद्यते इत्युक्ते का अर्थः? प्रतिपद्यते इत्यर्थः। ककारादि भेदं प्रतिपद्यते, प्राप्नोति इत्यर्थः। सरलः विषयः अस्ति। तत्र एवमस्ति, द्विविधः हि शब्दः। तत्र एवमस्ति, पश्यतु, तत्र एवं दत्तमस्ति, द्विविधो हि शब्दः, द्विविधो हि शब्दः, तत्र शब्दः प्राणाधिष्ठानः बुद्ध्यधिष्ठानश्च। स प्राणबुद्धिशक्तिभ्यां तत्र किं भवति? प्राणबुद्धिशक्तिभ्यां तत्र प्रतिलब्ध अभिव्यक्तिरर्थं बोधयति। स प्राणबुद्धिशक्तिभ्यां प्रतिलब्ध अभिव्यक्तिः अर्थं बोधयति। अर्थात् उभयोः, प्राणात् बुद्धि, तत्र उभयत्र प्राणशक्तिरपि अस्ति, बुद्धिशक्तिरपि उभयतः यद् यद् प्राप्नोति, यतः यत् उभयस्माद् यद् अभिव्यक्तिः भवति तद् अर्थं बोधयति। तत्र पश्यतु, एतत् पूर्वम् अस्माभिः उक्तं तदेव स एव विषयः। तत्र प्राणः बुद्धितत्त्वेन अन्तराविष्टः ऊर्ध्वम् अभिप्रवृत्ता, ततः तत्स्थानेषु विवर्तमानः अकारादिरूपेण भिन्नतया भासमानः अक्रमे शब्दात्मनि भेदानुरागमात्रं सन्निवेशयति इत्यर्थः। स्पष्ट पूर्वमुक्त प्रकारः एव किञ्चित् भिन्नैः शब्दैः अत्र प्रतिपादितः। तत्र बुद्धितत्त्वेन अन्तराविष्टः प्राणः अस्ति एव, बुद्धितत्त्वेन अन्तराविष्टः प्राणं वायुं प्रविशति इति, बुद्धि वायुं प्रविशति, प्राणवायुं प्रविशति इति वयं मनोभावमापद्य वायु प्राणवायु प्रविशति इति उक्तं। तदनन्तरं किं भवति? तत्तेजसा जठराग्निना प्रेरितः भूत्वा ऊर्ध्वम् अभिप्रवृत्तः भवति। तत्स्थानेषु किं भवति? कण्ठताल्वादिस्थानेषु संयोगविभागाभ्याम् अकारादिरूपेण भिन्नतया भासमानः अक्रमे शब्दात्मनि, अर्थात् शब्दः अक्रमः, तस्य क्रमः नास्ति, शब्द अक्रमे शब्दात्मनि भेदानुरागमात्रं सन्निवेशयति। भेदं तत्र भेदरूपेण वयं जपाकुसुम स्फटिक इति उदाहरणं स्मरतु। भेदानुरागमात्रं सन्निवेशयति इति तस्य आशयः। तर्हि तत्र किमस्ति? पुनरपि एकवारं पश्यामः। तत्र शब्दः द्विविधः, प्राणाधिष्ठानः बुद्ध्यधिष्ठानश्च, द्विविधो हि शब्दः इति तत्र उभयत्रापि अस्ति। तर्हि स शक्तिः कण्ठताल्वादिस्थानेषु संयोगविभागाभ्यां शब्दरूपेण विवर्तितो भूत्वा वर्णध्वनिरूपेण बहिरायाति। वायुसाहचर्येण एतद् भवति। तत्र कथम् उभयोरपि तत्र साहचर्यं पश्यामः। शब्दरूपेण बहिरायाति, वर्णध्वनिरूपेण बहिरायाति। वर्णध्वनिरूपेण बहिरागमनाय वायुसहचारः अपेक्षितः। वायोः सहचारं विना, साहचर्यं विना वर्णध्वनिरूपेण तद् बहिर्नायाति। तर्हि तस्मात् वायुसहचरितरूपेणैव एतत् सम्भवति। तस्मात् प्राणाधिष्ठानमस्ति शब्दः इति एकम्। तदनन्तरं विशिष्टस्य अर्थस्य बोधनाय ये शब्दाः अपेक्षिताः तेषां प्रयोगं वयं कुर्मः। अस्माकं मनसि कोऽपि अर्थः, तस्य विशिष्टस्य अर्थस्य बोधनाय वयं किं कुर्मः? शब्दानां प्रयोगं कुर्मः। विशिष्टस्य अर्थस्य बोधनाय शब्दप्रयोगः भवति। शब्दानां प्रयोगं वयं कुर्मः। तर्हि कः शब्दः कस्य अर्थस्य कृते इति चयनं कथं भवति? बुद्ध्या भवति। तर्हि बुद्ध्यधिष्ठानत्वमपि अत्र अस्ति। शब्दस्य
बुद्धिरूपा शक्तिरपि अस्ति। कारण बुद्धिं विना कस्य अर्थस्य कृते कः शब्दः प्रयोक्तव्यः इति कथं ज्ञायते? एतस्य शब्दस्य कृते एतस्य अर्थस्य कृते एषः शब्दः विपरीतमपि अस्ति। एतं शब्दं शृणोति चेत् एषः अर्थः ज्ञातव्यः इति अपि अस्ति। वक्तुः बोद्धुः द्वयोः अपि अस्ति। तर्हि तत् कथं भवति? तत्र बुद्धिः आवश्यकं। तर्हि वायोः साहचर्येणैव किं भवति? वर्णध्वनिरूपेण परिवर्तितः भवति। अनन्तरम् एतस्य शब्दस्य कृते एतस्य अर्थस्य कृते एषः शब्दः आवश्यकः इति कुत्र भवति निश्चीयते? बुद्धौ भवति। तर्हि उभयतापि तत्र किमस्ति? तेन कारणेन बुद्धिसहचरितमपि अस्ति तत्र। तेन कारणेन अनन्तरं यः शृणोति तस्यापि एवमेवमस्ति। सः शब्दं शृणोति, अर्थावबोधं करोति, विपरीतप्रक्रिया। प्रथमं तु वयं किं वदामः? अर्थस्य कृते शब्दस्य प्रयोगः, अपरः शब्दं श्रुत्वा अर्थं बुध्यति इति द्वयोः। अर्थात् श्रोता बोद्धा, श्रोता न वक्ता श्रोता च। वक्ता किं करोति? एकस्य अर्थस्य कृते एषः शब्दः इति बुद्धिविषयः। श्रोतुः कथमस्ति? शब्दं शृणोति, तर्हि सः किम् अवश्यमाति? एतस्य शब्दस्य एषः अर्थः इति सः गृह्णाति। तर्हि वक्तुः वा भवतु बोद्धुः वा भवतु, उभयोरपि बुद्धिसहचरितत्वं तु आवश्यकमेव। बुद्धेः विना एतत् न चलति। तेन कारणेन एतत् सर्वं बुद्धेः अधिष्ठानस्य लक्षणानि। तर्हि विषयद्वयम्। एकं तु बुद्ध्यधिष्ठानत्वं शब्दस्य, अपरं तु वायु अधिष्ठानत्वं। प्राण वायु इति प्राण, वायु इति अहं यद् वदामि तत् प्राण इति, प्राणवायु, वायु इति प्राणवायु। तर्हि प्राणवायोः साहचर्यमपि अस्ति, अधिष्ठानमपि अस्ति, बुद्धेः अधिष्ठानमपि अस्ति शब्दस्य बोधनाय इति तस्य आशयः। एतत् सिद्धान्तिमतमस्ति। तदेव तस्य प्राणे बुद्धौ च या शक्तिः व्यवस्थिता अस्ति, तस्य प्राणे बुद्धौ च या शक्तिः व्यवस्थिता अस्ति सा एषा किं भवति? उभया अपि शक्तिः, उभयशक्तिरपि इति करोतु। उभयशक्तिरपि ब्राकेट् मध्ये करणीयम्। उभयशक्तिरपि स्थानेषु इति कण्ठतालुवादि स्थानेषु वायोः संयोगविभागाभ्याम् इति अध्याहर्तव्यम्। तत्र नास्ति। वायोः संयोगविभागाभ्यां शब्दरूपेण विवर्तमाना प्रकाश्यमाना भेदं प्रपद्यते। कीदृशं भेदं? कचटतपाति भेदं प्राप्नोति इत्यर्थः शब्दरूपेण इति तस्य कारिकायाः अर्थः। तर्हि अस्मिन् प्रकरणे एषा अन्तिमा कारिका, एतेन सह तृतीयं मतम् एतत् उपस्थापितम्। अर्थज्ञानस्य शब्दरूपेण परिणामे तत्र मतत्रयम् उक्तं। तेषु मतेषु एतत्तु तृतीयं मतम् एतत् इति अस्ति। मतत्रयम् आगतम्। अजस्रवृत्तिर्यः इति द्वितीयं मतं, ततः पूर्वं कारिकाद्वयं वा कारिकात्रयम् उक्तं, तत् प्रथमं मतम्। एवम् आहत्य मतत्रयम् अत्र उपस्थापितम्। पठामः। तस्य प्राणे च या शक्तिः, तस्य प्राणे च या शक्तिः या च बुद्धौ व्यवस्थिता, या च बुद्धौ व्यवस्थिता
विवर्तमानास्थानेषु विवर्तमानस्थानेषु तैषा भेदं प्रपद्यते। तेषा भेदं प्रतिपद्यते। एवं तावदुक्त्वा इदानीम् अग्रे अग्रिमविषयः तत्र अग्रिमविषयः कः इति वयं पश्यामः। तत्र कारिका 118 तः 124 पर्यन्तं सर्वत्र वाग्रूपत्वमस्ति इति प्रतिपादयति। सर्वत्र वाग्रूपत्वं कुतः आरभ्य कियत्पर्यन्तं 118 तः 124 पर्यन्तम् अस्ति विषयः। जगति सर्वत्र शब्दरूपता अस्ति, सर्वत्र वाग्रूपत्वम् अस्ति। शब्दः जगत्कारणं, शब्दः जगत्कारणं, सर्वाः अपि प्रवृत्तयः शब्दमूलकाः, शब्दस्य ज्ञानानुगमकत्वम्, एते विषयाः अत्र चर्च्यन्ते। शब्दः जगत्कारणं, सर्वासामपि प्रवृत्तीनां शब्दमूलकत्वं, शब्दस्य ज्ञानानुगमकत्वं, शब्दस्य ज्ञानानुगमकत्वम् इति केचन विषयाः तत्र चर्च्यन्ते। शब्दस्य जगत्कारणत्वं, तत्र पुनः शब्दस्य ज्ञानानुगमकत्वम् इत्यादि विषयाः तत्र चर्च्यन्ते। पश्यामः तत्र के विषयाः भवन्ति इति। किञ्चित् दीर्घं प्रकरणमस्ति, 7-8 कारिकाः अस्मिन् प्रकरणे सन्ति, किञ्चित् दीर्घमस्ति। तर्हि कारिकां पश्यामः वयं। तत्र अग्रिमा कारिका अस्ति 18-100 कारिका। तत्र पठामः। एवमस्ति। प्रपञ्चस्य कारणं शब्दः इति अस्ति। अस्तु, पठामः। शब्देष्वेवाश्रिता शक्तिः, शब्देष्वेवाश्रिता शक्तिः विश्वस्यास्य निबन्धनी, विश्वस्यास्य निबन्धनी यन्नेत्रप्रतिभात्मायं यन्नेत्रप्रतिभात्मानं भेदरूपप्रतीयते। भेदरूपप्रतीयते। प्रातःकालतः काचित् समस्या अस्ति अत्र। स्क्रीन् दृश्यते वा? आं दृश्यते। पठामः। शब्देष्वेवाश्रिता शक्तिः,
शब्देष्वेवाश्रिता शब्देष्वेवाश्रिता शक्तिः शक्तिः विश्वस्यास्य निबन्धनी विश्वस्य विश्वस्यास्य आस्य निबन्धने निबन्धने यन्नेत्र प्रतिभात्मायम् यन्नेत्र यन्नेत्रप्रतिभात्मायम् प्रतिभात्मायम् भेदरूप प्रतीयते भेदरूपः प्रतीयते। भेदरूपप्रतीयते। शब्देषु एव आश्रिता शक्तिः विश्वस्य अस्य निबन्धनी यन्नेत्रः प्रतिभात्मायं भेदरूपः प्रतीयते। प्रतिभात्मा अयम् इति अस्ति तत्र पदच्छेदः। प्रतिभात्मा अयम् भेदरूपः प्रतीयते। शब्देष्वेव आश्रिता शक्तिः विश्वस्य अस्य निबन्धनी यन्नेत्रः प्रतिभात्मायं भेदरूपः प्रतीयते इति पदच्छेदः। अस्य विश्वस्य अर्थात् यत् अस्माकं पुरतः यत् दृक्प्रपञ्चम् अस्ति तस्य दृश्यप्रपञ्चं यत् पुरतः दृश्यते तत् अस्य विश्वस्य निबन्धनी शक्तिः निबध्यते अनया इति निबन्धनी इति अस्ति। व्यवहारकारणभूता इत्यर्थः। निबन्धनी इत्युक्ते व्यवहारकारणभूता इत्यर्थः। एतस्य विश्वस्य किञ्चित् व्यवहारकारणमस्ति। व्यवहारः चलति, तत्र व्यवहारस्य कारणं भवति। का अस्ति, किमस्ति कारणं? स व्यवहारकारणभूता शक्तिः। व्यवहारकारणभूता शक्तिः तस्य नाम निबन्धनी शक्तिः। व्यवहारकारणभूता शक्तिः नाम निबन्धनी शक्तिः कुत्र आश्रिता वर्तते? शब्देषु एव अर्थात व्यवहारकारणभूता शक्तिः वाच्यवाचकभावरूपा शब्देषु आश्रिता सूक्ष्मं तत्र वर्तते इत्यर्थः। अस्य विश्वस्य निबन्धनी शक्तिः अर्थात विश्वं तु व्यवहारेण भवति, प्रपञ्चं तु व्यवहारेण भवति, व्यावहारिकप्रपञ्चः एषः। तर्हि तस्य व्यवहारस्य काचित् शक्तिः तु आवश्यकी भवति, अन्यथा व्यवहारः तु न चलति। तर्हि व्यवहारकारणभूता या शक्तिः अस्ति सा शक्तिः शब्देषु एव आश्रिता वर्तते, शब्दम् आश्रित्य तिष्ठति। यदि वयं पश्यामः, यदि अर्थः अपि शब्दः अपि नास्ति, अर्थः अपि नास्ति, प्रपञ्च एव नास्ति। इदमन्धतमकृष्णं जायेत भुवनत्रयम् यदि शब्दाह्वयं ज्योतिरासंसारं न दीप्यते दण्डी। भवन्तः चिन्तयन्तु, एकवारं वाक् अपि नास्ति, अर्थोऽपि नास्ति चेत् पुनः प्रपञ्च एव नास्ति। प्रपञ्चस्य मूलकारणं नाम वागेव। वाग् इति नास्ति तर्हि किमपि नास्ति। तथैव शब्देषु आश्रिता भवति इति उच्यते। अत्र नेत्रम् इति शब्दः अस्ति। नेत्रशब्दस्य सामान्यतः कः अर्थः? चक्षुरिन्द्रियम् अर्थात् दृश्यग्राहकम् अस्ति तत्। नेत्रं नाम दृश्यग्राहकम्। परन्तु अत्र नेत्रशब्दस्य सः अर्थः नास्ति। यन्नेत्रः इति अत्र उच्यते। अस्यां कारिकायां यः नेत्रशब्दः भवति तस्य अयम् अर्थः नास्ति। अत्र किमस्ति? नेत्रेण यद् गृह्यते तदस्ति। नेत्राभ्यां यद् गृह्यते तद् इत्यर्थे नेत्रशब्दस्य प्रयोगः अस्ति।
अर्थात मूर्तवस्तूनि यन्नेत्र अस्ति, यन्नेत्र अस्ति, यन्नेत्र अस्ति इत्युक्ते शब्दस्वरूपं यस्य कस्यापि प्रकाशनं करोति। अर्थात यत्किमपि मूर्तरूपता अस्ति तत्सर्वम्, अर्थात नेत्रेण यद्यद् गृह्यते, नेत्रेण यद्यद् गृह्यते, यानि यानि मूर्तवस्तूनि गृह्यन्ते तानि सर्वाणि तत्सर्वं किमस्ति तत् प्रतिभात्मा भवति, प्रतिभात्मा भवति, अर्थात आरोपित रूपाणि भवन्ति इत्यर्थः। प्रतिभात्मा इति शब्दः तत् प्रतिभा विषयत्वात् इत्यर्थः। प्रतिभा विषयत्वात् प्रतिभा, केवलं प्रतिभासते, सत्यं नास्ति, तस्मादेव प्रतिभात्मा इति। प्रतिभाति इति शब्दः अस्ति खलु, प्रतिभाति, प्रतिभाति इति सत्यं नास्ति, प्रतिभाति इति तथा दृश्यते, तथा दृश्यते। यदा यदा रज्जुः सर्प इव प्रतिभाति, रज्जुः सर्परूपेण प्रतिभाति, तर्हि रज्जुः सर्पः जातः वा? तथा नास्ति, जातः न, केवलं भासते तथा। तर्हि प्रपञ्चे यानि वस्तूनि मूर्तद्रव्याणि पश्यन्ते तानि सर्वाणि अपि किमस्ति? प्रतिभात्मा, प्रतिभात्मा भवति। प्रतिभात्मा भवति इत्युक्ते आरोपित रूपाणि सन्ति, आरोपितानि भवन्ति, आरोपितानि भवन्ति इति कृत्वा तेन अयं भेदरूपः प्रतीयते, तेन कारणेन भेदरूपः प्रतीयते। कीदृश भेदरूपः? घटपटादिरूपेण भेदभावः प्रतीयते। तत्र एकैक वस्तुभिः परस्परं भिन्नमस्ति। यन्नेत्र प्रतिभा, यन्नेत्र प्रतिभात्मा इत्युक्ते चक्षुरिन्द्रियेण गृहीतानि नाना वस्तूनि इत्यर्थः। यन्नेत्र प्रतिभात्मा इत्यस्य नेत्रेन्द्रियेण अथवा चक्षुरिन्द्रियेण गृहीतानि नानाविधवस्तूनि इत्यर्थः। तानि सर्वाणि किं भवति? तानि सर्वाणि वस्तुतः किं भवति? प्रतिभात्मा भवति, प्रतिभात्मा भवति। प्रतिभात्मा इत्युक्ते आरोपित रूपभेदाः भवन्ति। तेन किं भवति? अयं भेदरूपः, अयं भेदरूपः व्यवहारः प्रतिपुरुषं प्रतीयते। तत्र एवमस्ति, वागेवार्थं पश्यति वाग्ब्रवीति, वागेवार्थं निहितं सन्तनोति, वाच्येव विश्वं बहुरूपं निबद्धं, तदेतदेकं प्रविभज्योपभुङ्क्ते इति प्रसिद्धमस्ति। एतद् तत्र वाक्तत्वमेव भोक्तृभोक्तव्यरूपेण भोगादिरूपेण च तत्र अस्ति। न बाह्यं वस्तु किञ्चित् अस्ति इति भावः। बाह्यं वस्तु किमपि नास्ति, वागेव अस्ति, अन्यत् किमपि नास्ति। वागेव अर्थं पश्यति, वाग् ब्रवीति, वागेव अर्थं निहितं सन्तनोति। पुनः किमस्ति तत्र? वाच्येव विश्वं बहुरूपं निबद्धं, तदेतदेकं शब्दतत्त्वं प्रविभज्य उपभुङ्क्ते इति तस्य आशयः। अत्र बाह्य किमपि कोऽपि वस्तुविशेषः नास्ति, वागेव अस्ति, तदेव अन्य मूर्तरूपेण प्रतिभाति इत्यर्थः। अन्यत् किमपि नास्ति। तदेव भोक्तव्यरूपेण भोगरूपेण च स्थितिः इति वयम् आरम्भे पठितवन्तः, स्मरति खलु? तत्र द्वितीयकारिका वा तृतीयकारिका अस्ति खलु, तत्र भोक्तृभोक्तव्यरूपेण भोगरूपेण च स्थितिः इति एका कारिका अस्ति। एकस्य सर्वबीजस्य
यस्य रूपमनेकधा इति तत्र वयं पठितवन्तः। भवन्तः कदाचित् स्मरेयुः, तत्र आरम्भसमये कारिका चतुर्थयं वा पञ्च कारिका किमस्ति तत्र तत्र एवमस्ति, एकस्य सर्वबीजस्य यस्य रूपमने यस्य चेयमनेकदा भोक्तृभोक्तव्यरूपेण भोगरूपेण च स्थितिः इति वयं तत्र पठितवन्तः। तर्हि किं बहिस्तनवस्तुविशेषः कोऽपि नास्ति, यदस्ति तत्सर्वं वागेव अस्ति इति तस्य आशयः। यदा तत्र एवमस्ति तद् एकैकस्य एतदनुसारं भिन्नं भिन्नं तत्र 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 वासनारूपेण तद् भिन्नं भिन्नं परिवर्तते इति अस्ति। तत्र एकैकः बाह्य अर्थे यदा पश्यति, यथावस्थिते वनितात्मनि बाह्य अर्थे वासनानुसारेण कुणप इति कामिनी इति भक्ष्यमिति तत्र एवमेवं भिन्न भिन्न रूपेण तां पश्यति। तत्र वासनानुसारं यदा एका वनिता अस्ति, स्त्री अस्ति, तां दृष्ट्वा एवं एकैकस्य मनसि एकैकविचारः भवति। मानवः कुणप इति विश्वसति, एक कामिनी इति भावेन पश्यति। यदा एक जन्तुः अस्ति, किञ्चित् सिंहादयः सन्ति चेत् तद् भक्ष्यमिति चिन्तयन्ति। तर्हि तत्र एवमस्ति, तत्र वासनाकारणेन तत्र भिन्न भिन्न रूपेण तत्र दृश्यते इति प्रतिभा भवति इत्यर्थः। तत्र एवं पश्यतु, यदा तत्र एवमस्ति, असत्यपि व्याघ्रागमने व्याघ्रः न आगतः, कदापि कुत्रचित् वने वयं प्रवासं कुर्मः, केनापि उच्यते हे व्याघ्रः आगतः। तर्हि व्याघ्रः आगतः इत्युक्ते यः शूरवीराः भवन्ति तेषाम् उत्साहः भवति तद् द्रष्टुं वा मारयितुं वा किमपि। कातराः भवन्ति, भयविह्वलाः भवन्ति, ते तत् श्रुत्वैव तत्रैव मरणं भवति, तेषां भयं भवति इति शब्दात् अर्थप्रतिभा भवति। एकैकस्य वाक्यमेकमस्ति, वाक्यं तु एकमेव अस्ति न, अर्थप्रतिभा भिन्नं भिन्नं भवति। तत्र एवमस्ति, व्याघ्रः आगतः इति वाक्यमेकं, तद् शूराणाम् उत्साहवर्धनं भवति, कातराणां भयं भवति। तर्हि वाक्यमेकमेव आसीत्, प्रतिभा भिन्नम् अभवत्। एवमेवं विश्वे अपि वाक् इति एकमेव अस्ति, तेन सम्पूर्णप्रपञ्चस्य व्यवहारः इति तस्य कथनस्य आशयः। तत्र एवमेव। तर्हि अनन्तरं तेन एवमेव एतादृशप्रयोगाः भवन्ति। यदा बाह्ये, तर्हि यदा बाह्यवस्तु किमपि नास्ति इति भवति, तर्हि कथं प्रतिभा भवति, प्रतिभानं कथं भवति? अरे बाह्ये वस्तु नास्ति चेदपि वाक् भवति एव। यदा उदाहरणं वन्ध्यासुतः इति प्रयोगः, वन्ध्यासुतः इति प्रयोगः, वन्ध्यायाः सुतः अस्ति वा? वन्ध्यासुतः इति तु नास्ति एव, तादृश बाह्यवस्तु नास्ति एव, परन्तु वाग् अस्ति खलु। वन्ध्यासुतः, राहोः शिरः, राहोः शिरः तु नास्ति एव। तर्हि एतत् सर्वं भवति, यदा बाह्यवस्तु नास्ति चेदपि प्रतिभा भवति, प्रतिभा भवति। तर्हि तदेव तस्य आशयः। वस्तुतः वाग् भिन्नं किमपि नास्ति। अर्थात् विश्वस्य उत्पत्तिः तादृशी शक्ति, वाच्यवाचक भावरूपा शक्ति वस्तुतः कुत्र अस्ति? तत्र वाचि एव भवति, ततः अयं घटपटादिरूप प्रतिभासः भवति इति तस्य आशयः। दीर्घं विवरणं प्रवृत्तं, तावत् पर्याप्तमिति मन्ये। तर्हि पुनरेकवारम् अन्वयं पश्यामः। अस्य विश्वस्य निबन्धनी शक्तिः शब्देषु एव आश्रिता वर्तते। यन्नेत्रः अस्ति अस्ति इति योजनीयं। यन्नेत्रः अस्ति,
यानि मूर्तरूपाणि सन्ति तत् प्रतिभात्मा भवति, प्रतिभासते, प्रतीतानि भवन्ति, आरोपितानि भवन्ति। तेन अयं भेदरूपः प्रतीयते। तेन अयं भेदरूपः प्रतीयते। जगति प्रपंचे तेन कारणेन एवं भेदरूपत्वं प्रतीयते इत्यर्थः। स्वरभेदाः अर्थभेदाः एतत् सर्वं शब्दनिबन्धनेन भवति इति वस्तुतः अग्रिमा कारिका भवति। तत्र इदानीम् एतां कारिकां पठामः, तदनन्तरम् अग्रिमकारिकां प्रति गच्छामः। शब्देष्वेवाश्रिता शक्तिः, शब्देष्वेवाश्रिता शक्तिः विश्वस्यास्य निबन्धनी, विश्वस्यास्य निबन्धने यन्नेत्र प्रतिभात्मायम् यन्नेत्र प्रतिभात्मायम् भेदरूप प्रतीयते। भेदरूप प्रतीयते। अग्रिमः श्लोकः षड्जादिभेदशब्देन षड्जातिभेदशब्देन व्याख्यातो रूप्यते यतः। व्याख्यातो रूप्यते यतः। तस्मादर्थविधा सर्वा शब्दमात्रासु निश्रिताः। शब्दमात्रासु निश्चिताः। पुनरेकवारं षड्जादिभेदशब्देन व्याख्यातो रूप्यते यतः। व्याख्यातो रूप्यते यतः। तस्मादर्थविधा सर्वा शब्दमात्रासु निश्रिताः। शब्दमात्रासु निश्रिताः। षड्जादिभेदः शब्देन व्याख्यातः रूप्यते यतः। तस्मात् अर्थविधाः सर्वाः शब्दमात्रासु निश्रिताः इति पदच्छेदः। षड्जादिभेदः शब्देन व्याख्यातः रूप्यते यतः। तस्मात् अर्थविधाः सर्वाः शब्दमात्रासु निश्रिताः इति। तत्र एवमस्ति, यतः इति आरम्भः। यतः इत्युक्ते यतः इति यस्मात् इत्यर्थः, यस्मात् कारणात् इत्यर्थः। तत्र यतः इत्युक्ते यस्मात् कारणात् षड्जादिभेदः शब्देन व्याख्यातः सन् रूप्यते। षड्जादिभेदः शब्देन व्याख्यातः सन् यतः रूप्यते। तस्मात् सर्वाः अर्थविधाः शब्दमात्रासु निश्रिताः इति अन्वयः। शब्दतत्त्वं यदस्ति तद्
सर्वेषामपि मूलप्रकृति अस्ति। सर्वेषामपि मूलप्रकृति शब्दमस्ति, शब्दतत्त्वमस्ति। तत्र समाख्येयशब्दाः अपि भवन्ति, असमाख्येयाः अपि शब्दाः अपि भवन्ति। सर्वेषाम् अर्थात् सर्वेषामपि समाख्येयाः विषयाः भवन्तु, असमाख्येयाः अपि। समाख्येयाः इत्युक्ते गौः, घटः, पटः इत्यादि प्रकृतिप्रत्ययसमन्विताः शब्दाः। प्रकृतिप्रत्ययसमन्विताः समाख्येयाः घटपटादयः, तस्यापि मूलप्रकृति शब्दतत्त्वमस्ति। प्रकृतिप्रत्ययरहिताः असमाख्येयाः षड्जादिभेदः, तेषामपि अर्थः शब्देन सह सम्बन्धितः अस्ति। षड्जादयः इति तत्र वयं जानीमः सप्तस्वराः। तत्र षड्जादिभेदः, षड्ज, ऋषभ, गान्धार, मध्यम, पंचम, दैवत, निषाद इति सप्तस्वराः। जानीमः सा रे ग म पा ध नि इति यदस्ति, तस्य एकैकस्य शब्दस्यापि एकैकस्य स्वरस्यापि एकैक नाम अस्ति। सा इति षड्जं, तदनन्तरं ऋषभं, ग इति गान्धारं, तदनन्तरं मकारः मध्यमं, प पंचमं, ध दैवतं, नि निषादम् इति सप्तस्वराः। एते असमाख्येयाः, एतेषां प्रकृतिप्रत्ययादयः न भवन्ति। तर्हि एते षड्जादिभेदः, षड्ज ऋषभादिभेदः, तदनन्तरम् उदात्तादिभेदः, सर्वे किं शब्देन व्याख्याताः। शब्देन तत्र शब्देन तत्र व्याख्याताः भवन्ति, प्रतिपादिताः भवन्ति, शब्देन सम्बन्धिताः भवन्ति। तर्हि तत्र शब्द यदा एतेषां भेदः, यः गायकः गायति चेत् सप्तस्वराणां भेदानाम् आधारेण तस्य गानं चलति। आहत्य रागाः बहवः सन्ति, परन्तु स्वराः, बेसिक् स्वराः सप्तैव सन्ति। तस्यैव भेदेन तत्र रागाणाम् अवगमनं भवति। तर्हि किं, यदि शताधिकरागाः भवन्ति चेत् सहस्राधिकस्वराः भवन्ति वा? न भवन्ति, केवलं सप्तस्वराः भवन्ति। सप्तस्वरैः तस्य भेदेन, शब्दभेदेन किं भवति? तस्मात् भेदात् वयं किम् अवगन्तुं शक्नुमः? शब्देन षड्जादिभेदः शब्देन व्याख्यातः सन् रूप्यते। तत्र रागभेदानां कारणं किमस्ति? सरगमपधनी मध्ये कोऽपि भेदः नास्ति, ते एव भवन्ति, परन्तु तत्र भेदः कः? शब्दभेदः। तत्र गानसमये रागभेदस्य कारणं किमस्ति? शब्दगतभेदेन रागभेदः भवति, एवमेव शब्दशक्तौ अधिष्ठित अर्थभेदः अपि भवति। शब्दशक्ति इति यदा सप्तस्वरैः एतावतां रागाणाम् आविष्कारः भवति शब्देन। एवमेव किमस्ति इति वदति, तत्र सर्वाः अपि अर्थविदाः, तस्मात् सर्वाः अपि अर्थविदाः, सर्वापि अर्थव्यवस्थाः शब्दमात्रासु, शब्दशक्तिषु निश्रिताः भवन्ति, आश्रिताः भवन्ति इत्यर्थः। यथा षड्जादिभेदः शब्देन यतः व्याख्यातः सन् रूप्यते,
यतः इति यस्मात् शब्दात् येन शब्देन तत्र व्याख्यातः सन् रूप्यते तस्मात् तस्य शब्दशक्तेः महत्त्वहेतोः तस्य शब्दशक्तेः महत्त्वात् किं भवति माहात्म्यात् तत्र किं भवति सर्वाः अर्थविदाः अर्थात सभी सर्वा अर्थव्यवस्था शब्दमात्रासु इत्युक्ते शब्दशक्तिषु निश्रिताः इति प्रयोगः। निश्रिताः इत्युक्ते आश्रिताः शब्दतादात्म्य आपन्नाः इत्यर्थः। निश्रिताः इत्युक्ते शब्द तादात्म्य आपन्नाः तत्र एव निश्रिताः आश्रिताः तत्र एव उक्तम्। अर्थात् षड्ज ऋषभ गान्धारादि शब्दैः स्वरैः एतावतां रागाणां प्रतिपादनं भवति तस्मात् अस्माभिः एतद् अवगन्तव्यं समस्त अर्थानामपि भेदः शब्द आधारितः भवति। शब्देन एतादृशं कर्तुं शक्यते शब्द आधारितः इत्यर्थः। इति तत्र असमाख्येय समाख्येयतयोः द्वयोः अपि यद् स्वीकृत्य तत्र उक्तम्। एकवारम् इदमत्र अवधेयं पश्यतु। असमाख्येय षड्जादयः समाख्येय गवादयश्च सर्व एषु अर्थाः शब्देषु अध्यारूढाः शब्दतादात्म्यापन्ना शब्दानुविद्धतिया प्रकाश्यन्ते। तत्र एव अस्ति। अन्यपि किञ्चित् अग्रे विवरणमस्ति तस्य आवश्यकता नास्ति तावत्पर्यन्तं प्रकाश्यन्ते इति तावत्पर्यन्तम् अस्ति। तस्मात् सर्वाः अर्थविधाः समाख्येयाः असमाख्येयाः वा शब्दमात्रासु निश्रिता आरूढा इति तस्य आशयः। सर्वस्यापि आधारः शब्दः इति कथनस्य आशयः। तावदेव वक्तव्यमस्ति। यतः षड्जादिभेदः शब्देन व्याख्यातः सन् रूप्यते ज्ञायते रूप्यते इति ज्ञायते तत्र रागादिभेदः। तस्मात् सर्वाः अर्थविधाः शब्दमात्रासु निश्रिताः भवन्ति। श्लोकं पठ। षड्जादिभेदशब्देन व्याख्यातो रूप्यते यतः व्याख्यातोरूप्यते यतः तस्मादर्थविधा सर्वा तस्मादर्थविदाः सर्वा शब्दमात्रासु निश्रिताः शब्दमात्रासु निश्रिताः। वर्गः बुधवासरे वयं पश्यामः।